मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः। मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः।
मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनो हरिः
मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः मङ्गलं भगवान् विष्णु मङ्गलं मधुसूदनः मङ्गलं पुण्डरीकाक्षः मङ्गलाय तनोहरिः